ॐ शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानामेकदन्तमुपास्महे वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुर्मे देव सर्वकार्येषु सर्वदा गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री श्रीगुरवे नमः गुरवे, गुरवे सर्वलोकानां विषजेबवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवा उपास्महे ॐ सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पद्मपत्रविशालाक्षी पद्मकेसरवर्णिनी नित्यं पद्मालयान्देवी सा मां पातु सरस्वती भगवती पूर्णेन्दुबिम्बानना ॐ त्रयं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकविवन्दना मृत्योर्मुक्षेयमामृतात् ॐ त्रयं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारु कविवन्दनां मृत्योर्मुक्षेयमामृतात् त्रयं वकं यजामहि सुगन्धिं पुष्टिवर्धनं उर्वारुकविभवन्दनामृत्योर्मुक्षेयमामृतात् भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला बालाश्यामला लललितादसा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललितादसा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललितादसा श्रीराम राम रामेति रमि रामि मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने हरे राम हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे हरे मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूतमुख्यं श्रीरामदूतं शिरसा नमामि कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदमपहर्तारं दातारं सर्वसम्पदा लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् ओ वागर्दाभिव सम्पृक्तौ वागद्दप्रतिपत्तये जगतः पितर वन्दे पार्वतीपरमेश्वरौ ॐ लक्ष्मी क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरी दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनी सरसिजां वन्दे मुकुन्दप्रियाम् उग्रवीरं महाविष्णुञ्ज्वलन्तं सर्वतोमुखं नृशिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहं मृत्युञ्जयाय रुद्राय नीलकण्ठाय सम्भवे अमृतेशाय सर्वाय श्रीमहादेवते नमः दीपज्योतिपरब्रह्म दीपं सर्वतोमोपहं दीपेन साध्यते सर्वं सन्ध्यादीपानमोऽस्तु ते शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाकारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यम् वन्दे विष्णुं भवभयहरं सर्वलोकैकनादम् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखप्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखप्रचोदयात् ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखप्रचोदयात् ॐ नागेन्द्रहाराय त्रिलोचनाय भस्माङ्गरागाय माहेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः मन्दाकिनी प्रमदनाद महेश्वराय मन्दारमुख्य पूजिताय तस्मै मकाराय नमः शिवाय शिवाय वदनारविन्द सूर्याय दक्षाध्वरनाशकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिकाराय नमः शिवाय वसिष्ठकुम्भोद्भवगौतमादिमुनीन्द्रदेवार्चितशेखराय चन्द्रार्कवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय एक्षस्वरूपाय जटादराय पिनाकहस्ताय सनातनाय सुधिव्य दिगम्बराय तस्मै यकाराय नमः शिवाय शिवपञ्चाक्षरमिदं पुण्यं यः शिवसन्निधौ शिवलोकमवाप्नोति सह मोदते कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तिकदामो कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तीकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तिकदामोदराय नमः ॐ कार्तीकदामोदराय नमः ॐ कार्तीकदामोदराय नमः ॐ कार्तीकदामोदराय नमः ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदा शिवाय श्रीमन्महादेवाय नमः ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदा शिवाय श्रीमन्महादेवाय नमः नमस्ते अस्तु विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय ॐ नमः शिवाय हर हर महादेव शम्भो शम्भोशङ्कर ॐ नमः शिवाय शिवाय परमेश्वराय चन्द्रशेखराय नमो भवाय गुणसम्भवाय शिवताण्डवाय नमः शिवाय परमेश्वराय चन्द्रशेखराय नमो भवाय गुणसम्भवाय शिवताण्डवाय नमः शाय नागभूषणाय नमो शिवाय परमेश्वराय चन्द्रशेखराय नमवा भवाय गुणसम्भवाय शिवताण्डव योगाय योगी श्रेष्ठाय योगदायकाय नमः योगाय योगी श्रेष्ठाय योगदायकाय नमः शिवाय परमेश्वराय चन्द्रशेखराय नमः भवाय गुणसं शिवताण्डवाय नमः शिवाय परमेश्वराय चन्द्रशेखराय नमः भवाय गुणसम्भवाय शिवताण्डवाय नमः शिवाय परमे